स निर्गणस्तु शिवस्मृतः ऊर्ध्वयो यत्र विश्रान्ति सत्परेनाथमाश्रये शिवोकर्मा गुणो भावे शक्तिकर्मो गुणैः सह कत्रं कर्तृतं यो रक्य यत्रेण नाथमाश्रये सूर्या च पराशक्ति निरधमस्तु परशिवः धर्मयोद्धर्मकर्ताभिनस्तं परं नाथमाश्रये साकारा तु महाशक्ति निरङ्कारी सदा शिवः आन्तरालो महानाथस्तमलक्षं सदाश्रये द्वेतरूपा शिव उच्यते श्रीनाथपरमाद्यैव स्तत्महं सर्वदाश्रये शवस्त सी जायते देह शिवाल प्राण उच्य श्री जायते नाथ चश्रिए शक्ति भवन्माता रूपो भवेन पिता गुरोर्भवन्नाथ गुरुतरमाश्रिए करोति माता तु पिता विषयपूर्णता वर्णव्यहति देशम शिवेना वर्णव्यहतीशक्तिया शिवनाश्रवमर्दनाथेनाश्रमस्व स्तमस्ताश्रय्श्रिए शक्तिच्छया भवेद्भोग सद्गया शिवदेहिनां समचर्या तु नाथेन तथा समत्वमिहाश्रये शक्तिरूपो भवेद्वेदो वेदान्तशिवरूपकः नादरूपश्च सिद्धान्तस्तसिद्धान्तमिहाश्रये कमवरचे भवे शक्ति ज्ञान धारो भवे शिव योगी भक्ति नाथे तम योगे चशहाश्रिए सलोके सुखम शक्ता परलोके शिवे न पदम नाथे न निर्वाण निर्वाण प्रवृत्तिर्जायते शक्त्या निवृत्तिशवतस्मृता प्रवृत्तेश्च निवृत्ते स्वात् आधारं नाथमाश्रये शक्तिर्दशमहाविद्या रुद्रा एकाधिकशिवात् नाथानमहाविद्या नाथास्तन्नाथमाश्रये इति श्री अभयप्रदानस्तोत्रं सम्पूर्णा ॐ चैतन्यकानिपनाथाय नमः